व्याघ्रस्ते गजेन्द्रे रुदति शरभसन्तार्क्ष्यमारुह्य धावन् व्याघूर्णन्माल्यभूषा वसनपरिकरो मेघगम्भीरघोषः आबिभ्राणो रथाङ्गम् शरमसिमभयम् शङ्खचापौ सखेटौ हस्तैः कौमोदकीमप्यवतु हरिरसा वंहसाम् संहतेर्नः नक्राक्रान्ते करीन्द्रे मुकुलितनयने मूलमूलेति खिन्ने नाहम् नाहम् न चाहम् न च भवति पुनस्तादृशो मादृशेषु इत्येवम् त्यक्तहस्ते सपदि सुरगणे भावशून्ये समस्ते मूलम् यत्प्रादुरासीत् स दिशतु भगवान् मङ्गलम् सन्ततम् नः प्रातः स्मरामि भवभीतिमहार्तिशान्त्यै नारायणम् गरुडवाहनमञ्जनाभम् ग्राहाभिभूतमदवारणमुक्तिहेतुम् चक्रायुधम् तरुणवारिजपत्रनेत्रम् प्रातर्नमामि मनसा वचसा च मूर्ध्ना पादारविन्दयुगलम् परमस्य पुंसः नारायणस्य नरकार्णवतारणस्य पारायणप्रवणविप्रपरायणस्य प्रातर्भजामि भजतामभयङ्करम् तम् प्राक् सर्वजन्मकृतपापभयावनुत्यै यो ग्राहवक्त्रपतिताङ्घ्रिगजेन्द्रघोर शोकप्रणाशनकरो धृतशङ्खचक्रः श्लोकत्रयमिदम् पुण्यम् प्रातरुत्थाय यः पठेत् लोकत्रयगुरुस्तस्मै दद्यादात्मपदम् हरिः श्लोकत्रयमिदम् पुण्यम् प्रातरुत्थाय यः पठेत् लोकत्रयगुरुस्तस्मै दद्यादात्मपदम् हरिः उद्यद्भानुसहस्रभास्वरपरव्योमास्पदम् निर्मल ज्ञानानन्दघनस्वरूपममल ज्ञानादिभिः षड्गुणैः जुष्टम् सूर्यजनाधिपम् धृतरथाङ्गाब्जादिभूषोज्ज्वलम् श्रीभूसेव्यमनन्तभोगिनिलयम् श्रीवासुदेवम् भजे आमोदे भुवने प्रमोद उत सम्मोदे च संकर्षणम् प्रद्युम्नम् च तथा निरुद्धमपि तान् संहार सृष्टिस्थितिः कुर्वाणान्मतिमुख्यषड्गुणवरैर्युक्ताम् श्रीयुग्मात्मकैः व्यूहाधिष्ठितवासुदेवमपि तम् क्षीराब्धिनाथम् भजे वेदान्वेषणमन्तरात्रिभरणक्ष्मोद्धारणप्रश्रित प्रह्लादावनभूमिभिक्षण जगद्विक्रान्तयो यत्क्रियाः दुष्टक्षत्रनिबर्हणम् दशमुखाद्युन्मूलनम् कर्षणम् कालिन्द्यातिपापकम् सनिधनम् यत्क्रीडितम् तन्नुमः यो देवादिचतुर्विधेषु जनिषु ब्रह्माण्डकोशान्तरे सम्भक्तेषु चराचरेषु च विशन्नास्ते सदान्तर्बहिः विष्णुस्तम् निखिलेष्वणुष्वणुतरम् भूयस्सु भूयस्तरम् स्वाङ्गुष्ठप्रमितम् च योगिहृदयेष्वासीनमीशम् भजे श्रीरङ्गस्थलवेङ्कटाद्रिकरिगिर्यादौ स्थाने ग्रामनिकेतनेषु च सदा सान्निध्यमासे दृशे अर्चारूपिणमर्चकाभिमजितः स्वीकुर्वते विग्रहम् पूजाम् चाखिलवाञ्छितान् नितरते श्रीशाय तस्मै नमः
प्रातर्विष्णोः परत्वादिपञ्चकस्तुतिमुत्तमाम् पठन् प्राप्नोति भगवद्भक्तिम् वरदनिर्मिताम् प्रातर्विष्णोः परत्वादिपञ्चकस्तुतिमुत्तमाम् पठन् प्राप्नोति भगवद्भक्तिम् वरदनिर्मिताम्